करणावतारं संसारसारं मय्यन्नहारं सदा मन्तप्रजारविन्दे भवान् भवानी सहितं नमामि माता भवानी पितां भवानी बन्धु भवानी स्वरो भवानी विद्या भवानी द्रैण भवानी यतो यतो यानि ततो भवानी ध्रुवाश ध्रुवाश स्वयं सैन्य शुक्लस्य यात्रे धामासे प्रेमदिनाद्यताद्यता भगवते वाजुबाई लक्ष्मी सत्यनारायण धर्मास्तु रतन दीपं धूपं परकल्पयामि नमः। रतन दीपं धूपं परकल्पयामि नमः। समर पोषण पोषण था सप्तवर्षि ऋतुतय आसनाय नमः पद्मासनाय नमः शंकर पद्मासनाय नमः गरुडासनाय यमासनं ते गरुडासनाय यमासनं ते वाचनाय लक्ष्मीपदं वरकारमे सनातनादि सनातनं प्रवासरूपां पुरान्दवाकृतशस सरोपां धियमपरां कृतवदायवारिण वारा दिगाः प्रणोक्यसोजिमोह वस्तुकोद्वैमामृडा भुषागतः कौमादिके कमलकोरागहसतं कोद्भगवान् करुणाजपते वामा।